Namaste, dear readers. Happy Chaitra Navaratri. Today, we will be chanting the stotra of Goddess Mahalakshmi, which was sung by Lord Narayana. Stavanam Shrunu Devendra Mahalakshmya Sukhapradam Kathayami Sugopyam Cha Trishu Lokeshu Durlabham Narayana Uvacha देवी त्वां स्तोतुमिच्छामि न क्षमा स्तोतुमीश्वराः बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अनिवार्यगुणाढ्यां च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसा पारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्याधिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किम् यया विना जगत्सर्वमबीजं निष्फलं ध्रुवम् यया स्तनन्धयानां च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मान् अतिकातरान् वयं त्वच्चरणां भोजे प्रपन्नाः शरणं गताः नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै महालक्ष्म्यै नमो नमः कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र माता पुत्रदोषं तं विहाय च गच्छति स्तनन्धयेभ्य इव मे हे मातर्देहि दर्शनम् कृपां कुरु कृपा सिन्धो त्वमस्मान् भक्तवत्सले इत्येवं कथितं वत्स पद्मायाश्च शुभावहम् सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इत्युक्त्वा श्रीहरिस्तं च तत्रैवान्तरधीयत देवो जगाम क्षीरोदम् सुरैः सार्धं तदाज्ञया इति श्री ब्रह्मवैवर्ते महापुराणे तृतीये गणपतिखण्डे नारदनारायण संवादे लक्ष्मीस्तवकवचपूजाकथनं नाम 22तमोऽध्यायः. The Palashruti says, thus is the stotra of Goddess Padma, which invites auspiciousness, which gives happiness, liberation. This is the essence of everything. This gives good fortune and gives wealth. This stotra is highly meritorious and virtuous in nature. One who recites this during the puja, the ritualistic worship of Goddess Mahalakshmi, does not leave or abandon such a devotee's house ever. Having said this, Hari disappeared there and he went to Kshetra Arnava by the order of Devi.